श्री गणेशाय नमः। अथ श्री सूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यम् उदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋगयजुः सामसंभवैः उपस्थाय महायोगम् देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओङ्खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमम् आपो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथ श्री ब्रह्म प्रोक्तः सूर्यस्तवराजः ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपसनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसा फलदातारं दुःखदं पापिनां सदा
कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपम् अरूपं कर्मबीजकं ब्रह्मविष्णुमहेशानाम् अंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरं शश्वदरसहरं पश्चात् रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद् गुह्यतरं परं त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः स प्रमुच्यते आन्ध्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवं महाकुष्ठी च गलितश्चक्षुरहीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा माशं कृत्वा हविष्यान्नं श्रुत्वा तो मुच्यते ध्रुवं स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजतं सुतौ इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा तौ निषेव्य दिनेशं तं नीरुजौ सम्बभूवतुः। अथ श्री आदित्य कवचम्। ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वाल्खिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो
ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीसूर्यदेवार्पणमस्तु। अथ श्रीसूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यम् उदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋगयजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओङ्खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमम् आपो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि
प्रज्वाल्य विहिनीं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथ श्री ब्रह्म प्रोक्तः सूर्यस्तवराजः। ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपसनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसा फलदातारं दुःखदं पापिनां सदा कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपम् अरूपं कर्मबीजकं ब्रह्मविष्णुमहेशानाम् अंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरं शश्वदरसहरं पश्चात् रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद् गुह्यतरं परं त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः प्रमुच्यते आन्ध्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवं महाकुष्ठी च गलितश्चक्षुरहीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा मासं कृत्वा हविष्यान्नं श्रुत्वा तो मुच्यते ध्रुवं स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजतं सुतौ इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा तौ निषेव्य दिने तं नीरुजौ सम्बभूवतुः। अथ श्री आदित्य कवचम्। ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वाल्खिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः
द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् श्रीसूर्यदेवार्पणमस्तु। अथ श्रीसूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यम् उदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋगयजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओङ्खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमम् आपो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं
विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथ श्री ब्रह्म प्रोक्तः सूर्यस्तवराजः ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपसनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसा फलदातारं दुःखदं पापिनां सदा कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपम् अरूपं कर्मबीजकं ब्रह्मविष्णुमहेशानाम् अंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरं शश्वदरसहरं पश्चात् रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद्गुह्यतरं परं त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः स प्रमुच्यते आन्ध्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवं महाकुष्ठी च गलितश्चक्षुरहीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा मासं कृत्वा हविष्यान्नं श्रुत्वा तो मुच्यते ध्रुवं स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजतं सुतौ इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा तौ निषेव्य दिने तं नीरुजौ सम्बभूवतुः। अथ श्री आदित्य कवचम् ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य
वेदरूपमनामयं तुष्टावपरया भक्त्या वाल्खिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् श्रीसूर्यदेवार्पणमस्तु। अथ श्री सूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यम् उदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋगयजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओङ्खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमम् आपो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते
नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथ श्री ब्रह्म प्रोक्तः सूर्यस्तवराजः ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपसनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसा फलदातारं दुःखदं पापिनां सदा कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपम् अरूपं कर्मबीजकं ब्रह्मविष्णुमहेशानाम् अंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरं शश्वदरसहरं पश्चात् रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद्गुह्यतरं परं त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः स प्रमुच्यते आन्ध्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवं महाकुष्ठी च गलितश्चक्षुरहीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा
माशं कृत्वा हविष्यान्नं श्रुत्वा तो मुच्यते ध्रुवं स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजतं सुतौ इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा तौ निषेव्य दिनेशं तं नीरुजौ सम्बभूवतुः। अथ श्री आदित्य कवचम्। ॐ अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वाल्खिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् श्रीसूर्यदेवार्पणमस्तु। अथ श्री सूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यम् उदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋगयजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं
कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओङ्खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमम् आपो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथ श्री ब्रह्म प्रोक्तः सूर्यस्तवराजः ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपसनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसा फलदातारं दुःखदं पापिनां सदा कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपम् अरूपं कर्मबीजकं ब्रह्म विष्णुमहेशानाम् अंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं
सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरं शश्वदरसहरं पश्चात् रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद् गुह्यतरं परं त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः स प्रमुच्यते आन्ध्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवं महाकुष्ठी च गलितश्चक्षुरहीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा मासं कृत्वा हविष्यान्नं श्रुत्वा तो मुच्यते ध्रुवं स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजतं सुतौ इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा तौ निषेव्य दिने तं नीरुजौ सम्बभूवतुः। अथ श्री आदित्य कवचम्। ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वाल्खिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन
वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् श्रीसूर्यदेवार्पणमस्तु। अथ श्रीसूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यम् उदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋगयजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओङ्खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमम् आपो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः
अथ श्री ब्रह्म प्रोक्तः सूर्यस्तवराजः। ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपसनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसा फलदातारं दुःखदं पापिनां सदा कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपम् अरूपं कर्मबीजकं ब्रह्मविष्णुमहेशानाम् अंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरं शश्वदरसहरं पश्चात् रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद्गुह्यतरं परं त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः स प्रमुच्यते आन्ध्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवं महाकुष्ठी च गलितश्चक्षुरहीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा मासं कृत्वा हविष्यान्नं श्रुत्वा तो मुच्यते ध्रुवं स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजतं सुतौ इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा तौ निषेव्य दिनेशं तं नीरुजौ सम्बभूवतुः। अथ श्री आदित्य कवचम्। ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वाल्खिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते
अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीसूर्यदेवार्पणमस्तु। अथ श्रीसूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यम् उदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋगयजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओङ्खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमम् आपो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरं
इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथ श्री ब्रह्मप्रोक्तः सूर्यस्तवराजः। ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपसनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसा फलदातारं दुःखदं पापिनां सदा कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपम् अरूपं कर्मबीजकं ब्रह्मविष्णुमहेशानाम् अंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरं शश्वदरसहरं पश्चात् रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद् गुह्यतरं परं त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः स प्रमुच्यते आन्ध्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवं महाकुष्ठी च गलितश्चक्षुरहीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा मासं कृत्वा हविष्यान्नं श्रुत्वा तो मुच्यते ध्रुवं स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजतं सुतौ इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा तौ निषेव्य दिनेशं तं नीरुजौ सम्बभूवतुः। अथ श्री आदित्य कवचम्। ॐ अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वाल्खिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः
घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् श्रीसूर्यदेवार्पणमस्तु। अथ श्रीसूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यम् उदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋगयजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओङ्खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमम् आपो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः
नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरम् हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथ श्री ब्रह्म प्रोक्तः सूर्यस्तवराजः ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपसनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसा फलदातारं दुःखदं पापिनां सदा कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपम् अरूपं कर्मबीजकं ब्रह्मविष्णुमहेशानाम् अंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरं शश्वदरसहरं पश्चात् रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद्गुह्यतरं परं त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः स प्रमुच्यते आन्ध्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवं महाकुष्ठी च गलितश्चक्षुरहीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा मासं कृत्वा हविष्यान्नं श्रुत्वा तो मुच्यते ध्रुवं स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजतं सुतौ इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा तौ निषेव्य दिनेशं तं नीरुजौ सम्बभूवतुः।
अथ श्री आदित्य कवचम्। ॐ अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वाल्खिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीसूर्यदेवार्पणमस्तु। अथ श्री सूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यम् उदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋगयजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ओङ्खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमम् आपो ज्योतिरसोऽमृतम्
भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथ श्री ब्रह्म प्रोक्तः सूर्यस्तवराजः ब्रह्मोवाच तं ब्रह्म परमं धाम ज्योतिरूपसनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसा फलदातारं दुःखदं पापिनां सदा कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपम् अरूपं कर्मबीजकं ब्रह्मविष्णुमहेशानाम् अंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणां प्रत्यक्षं सर्वलोकानाम् अप्रत्यक्षं मनोहरं शश्वदरसहरं पश्चात् रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद् गुह्यतरं परं
त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः स प्रमुच्यते। आन्ध्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवम्। महाकुष्ठी च गलितश्चक्षुरहीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा माशं कृत्वा हविष्यान्नं श्रुत्वा तो मुच्यते ध्रुवम्। स्नानं च सर्वतीर्थानां लभते नात्र संशयः पुष्करं गच्छतं शीघ्रं भास्करं भजतं सुतौ। इत्येवमुक्त्वा सविधिर्जगाम स्वालयं मुदा तौ निषेव्य दिने तं नीरुजौ सम्बभूवतुः। अथ श्री आदित्य कवचम्। ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम्। श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वाल्खिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः
सूर्यलोकमवाप्नुयात्। श्रीसूर्यदेवार्पणमस्तु।